सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। चतुर्थः श्लोकः। वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्त्विति नेमतुस्तान्। पदच्छेदः। वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिः नः अस्तु इति नेमतुः तान्। अन्वयः। वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ नः हरिस्मृतिः अस्तु इति तान् नेमतुः। सनकादयः जयविजयौ शप्तवन्तः। अथ शापाकारं वर्णयति। वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति। वैकुण्ठलोकानुचितप्रचेष्टौ वैकुण्ठलोके अनुचिता प्रचेष्टा ययोः तौ रजस्तमक्षोभरहिते वैकुण्ठे अनुचिता इतः प्राक् कस्यापि अनुत्पन्ना सदतिक्रमरूपा चेष्टा व्यापारः ययोः तौ रजस्तमो विकारवर्जिते अस्मिन् वैकुण्ठलोके अयोग्या या प्रचेष्टा प्रवृत्तिः ययोः तौ सज्जनानाम् अवमानरूपो व्यापारः तद्वन्तौ इत्यर्थः। अनेन देशकालानुचितप्रचेष्टानाम् अचिरेण कष्टा गतिः अवश्यं भाविनी इति सूचितम्। भगवन्तं द्रष्टुम् आगच्छतः जनस्य अवरोधः परमसात्विके वैकुण्ठलोके न युक्तः। तथा प्रवृत्तस्य जयविजययोः वैकुण्ठवासे अर्हता नास्ति इति सनकादीनां मतम्। अत एव कष्टौ अतिक्रूरौ दुष्टौ जयः विजयश्च दैत्यगतिं भजेतम् आसुरीं योनिं भजेतम् युवां प्राप्नुयाताम्। भज सेवायाम् इत्यस्मात् विधौ लिङ्लकारे परस्मैपदे मध्यमपुरुष द्विवचनम्। त्वं भजेः युवां भजेत यूयं भजेत इति। अनेन प्रकारेण प्रशप्तौ इति मुनिभिः प्रशप्तौ भवदाश्रयौ भवान् आश्रयः ययोः तौ भगवच्चरणाश्रितौ भवत्किङ्करो तौ जयविजयौ भवदाश्रयौ आस्तामिति अग्रे जयविजयकर्तृक हरिस्मृतिप्रार्थनायां हेतुः। तौ भवत्पार्षदौ जयविजयौ किम् उक्तवन्तौ? नः हरिस्मृतिः अस्तु नः अस्माकं मे नौ नः हरिस्मृतिः अस्तु हरिस्मृतिः जायताम् इति प्रार्थनायाम् अस् भुवि इत्यस्मात् लोट्लकारे रूपम्। अग्रिमजन्मसु अस्माकं भवत्स्मरणं भवतु इति। आचार्याः सूचयन्ति यत् नौ इति वक्तव्ये नः इति बहुवचनोपादानम् अग्रिमजन्मसु अस्मत् सन्तानानां प्रह्लाद महाबलि प्रभृतीनामपि हरिस्मरणलाभाय इति भावः। हरिस्मृतिः अस्तु इति सम्प्रार्थ्यमानौ तौ जयविजयौ तान् सनकादीन् नेमतुः साष्टाङ्गपातं प्रणामं चक्रतुः। नम इत्यस्मात् लिट्लकारे परस्मैपदे प्रथमपुरुष द्विवचनं ननाम नेमतुः नेमुः। न तु शापमोक्षम् अयाचेताम् इति भावः। भागवते तृतीये स्कन्धे 15 अध्याये
तद्वाममुष्य परमस्य विकुण्ठभर्तुः कर्तुं प्रकृष्टमिह धीमहि मन्दधीभ्यां लोकानितो व्रजतमन्तरभावदृष्ट्या पापीयसस्त्रय इमे रिपवोऽस्य यत्र अन्तर्भावदृष्ट्या भेदभावदर्शननिमित्तम् इतः वैकुण्ठात् पापीयसः पापबहुलान् लोकान् युवां व्रजत इति सनकादयः शप्तवन्तः। तदा हरेः अनुचरो तौ उरुबिभ्यतः अतिकातरेण अतीव दुःखेन तत्पादग्रहौ अपतताम्। सनकादीनां पादनमस्कारं कृतवन्तौ। अनन्तरं जयविजयौ प्रार्थितवन्तौ। वः अनुतापकलया इह वैकुण्ठात् अधोऽधः व्रजतोः नौ भगवत्स्मृतिघ्नः मोहः मा भवेत्। अर्थात् भगवत्स्मृतिः सर्वदा भवेत्। रजस्तमो विकाररहिते अस्मिन् वैकुण्ठलोके अनुचितव्यापारो युवाम् आसुरीं योनिं प्राप्नुयाताम् इति सनकादिभिः शप्तौ तौ जयः विजयश्च अस्माकं सदा हरिस्मृतिरस्तु इत्येवं प्रार्थयमानौ तान् प्रणामं चक्रतुः इति सारः। वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्तु इति नेमतुस्तान्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवादः।